श्री
సత్య సాయి భగవన్ తవ సుప్రభాతం ఆదాయ దివ్య కుసుమాని మనోగరాని శ్రీపాద పూజన విధిం భవతంగ్రిమూలే కర్తుం మగో సుగతయా ప్రవిపంది భక్తాః శ్రీ సత్య సాయి భగవన్ తవ సుప్రపాదం దేశాంతరాగత పుత స్తవ దివ్యమూర్తిం సందర్శనావిరతి సంయుత చిత్తవృత్త్యా వేదోక్త మంత్రపతనేన లసంత్యజశ్రం శ్రీ సత్యసాయి భగవన్ తవ సుప్రభాతం ఉదచరిత్ర అఖండకీర్తిం వ్యాప్తాం తికందర విశాల ధరాదలేష్మిన్ జిజ్ఞాశులోక ఉపతిష్టతి చాశ్రమేష్మిన్ సత్య సాయి భగవన్ తవ సుప్రపాదం సీతా సతీ సమవిశుద్ధ హృదంబుజాతా భవంగనా కరగృహీత సుపుష్పహారా స్తున్వంది దివ్యనుతిభిః పనిభూషణం పా శ్రీ సత్య సాయి భగవన్ తవ సుప్రభాతం సుప్రభాతమిదం పుణ్యం యే పఠంతి దినే దినే తే విశంతి మంగళం గురుదేవాయ మంగళం జ్ఞానదాయినే మంగళం ప్రతివాసాయ మంగళం
गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन् ज्योतिभिः सेदसादनम् प्रणो देवी सरस्वती वाजेभिः वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उदोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातरिषु शिवतमा शिवं बभूवते धनुः शिवाशरव्यायातवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुपाशन्तमया गिरिशङ्काभिचाकशी यामिषुं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवां गिरित्रतां कुर्माहि पुंसि पुरुषं जगत् शिवे नमजसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगद यक्ष्मपुंसुमना असत् अध्यवोचदति वक्ता प्रथमो दैव्योऽभिषक् अहेकश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये क्षेमागुं रुद्र अभितो दिक्षुः श्रिता सहस्रशो वैशागुङ्गेण ईमहे असव्यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अधो ये अस्य सत्त्वादोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोर्जाम् याश्च ते हस्त इषवः पराता भगवो वप अवदत्यधनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्य शल्याणामुखा शिवो नः सुमना भव विज्यं धनुक्रमर्दिनो विशल्यो पाणवागुं पुता अनीशन्नस्येषव आबुरस्य निषङ्गतिः या ते हेतर्मीनुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वम यक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् पृणक्तु विश्वतः अधो यिषुधिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकार्णिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युं जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पतीनां पतये नमो नमो बभ्लुषाय विद्यादिनेनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय दताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां
पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्मृताय औषधीनां पदये नमो नम उच्चैर्घोषायान्क्रन्दयते पत्नीनां पदये नमो नम कृत्स्नवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पदये नमो नमः रघुभाय निषङ्गिणे सेनानां पदये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते स्थायूनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः सृणाविभ्यो जिगागुंसद्भ्यो मुष्णतां पदये नमो नमोऽसि मध्यो लक्तञ्चरद्यप्रकृन्तानां पदये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पदये नमो नम इषुमध्योदन्वाविभ्यश्च भो नमो नम आदन्वानेभ्यप्रतिदधानेभ्यश्च भो नमो नम आयच्छद्भ्यो विसृजभ्यश्च भो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च भो नमो नम आसीनेभ्यश्च यानेभ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नमाभ्याभिनेभ्यो विविध्यङ्गेभ्यश्च भो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च भो नमो नमो कृत्स्येभ्यो कृत्सपदिभ्यश्च भो नमो नमो प्रातेभ्यो प्रातपदिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रतिभ्यो रतेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च भो नमो नमो मृगयुभ्यश्वनिभ्यश्च भो नमो नमः श्वभ्यश्वपदिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्ठाय च नमो वेणुष्ठमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्व्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिन्दते च नमो वर्मिणे च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेशुधिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः ताट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैषन्ताय च नमः कोप्याय च वट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च टप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमः आर्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शष्प्याय च फेण्याय च नमः सिकत्याय च प्रभाक्याय च नमः हिरण्याय च प्रपद्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काढ्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो अगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्रिकेभ्यो देवानागम् हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आविवत्केभ्यः त्रापे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभिर्मा रोमो येषां किञ्च नाममत् या ते रुद्र शिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृणजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् ृणारो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छं च योश्च मनुराय ये पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानो वदे पितरं मोद मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदे अविष्मन्तो नमसा विधेमते आराध्ये गोघ्न उत पूरुषग्ने क्षयद्वीराय सुन्नमस्मे ते अस्तु रक्षा च नो अधि च देव रोग्यता च नः शर्म यच्छ सुहिश्रुतं गप्तसदल्युमान मृगन्न भीममुपहत्तुमुग्रम् ऋणाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मदिरकायोः
अवस्थिरा भगवद्यस्तनुष्वमीन्वस्तोकायतनयाय मृणया ईणुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निदाय कृत्तिम् वसा न आचर पिनाकम् त्रिप्रदायहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या देशागुम् सहस्रयो जने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भवा अधि नीलग्रीवा श्रितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवा श्रितिकण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखा सक्रवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विमतो जनान् ये पताम् पतिरक्षय ऐलभृदायव्युदः ये तीर्थानि प्रचरन्ति सुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंशश्च दिशो रुद्रामिदस्थिरे तेषागुम् सहस्रयो जने भदन्तानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येन्तरिक्षे ये दिवि ये शामन्नम् पातो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतिचेर्दशो दिचेर्दशो द्वास्तेभ्यो नमस्ते नो मृणयन्तु देयम् विष्मो यश्च नो द्वेष्टितम् भोजम् हे दधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वाम्भुवनाभिवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतम् पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वाणवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टु हि यश्विशुसुतन् वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रम् नमो निर्देवमसुरन्दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजो यगु शिवाभिमर्शनः ॐ शान्ति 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 अग्ना विष्णु सजोष सेवा वर्तन्तु वाङ्गिरः युम्नैर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे अपारश्च मे ज्ञानश्च मे सुश्च मे चित्तम् च महाधीतम् च मे वाच्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च महोजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे जैष्ठ्यम् च म आधिपत्यम् च मे स्वस्तिप्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः
समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। Thank you.
ترجمة
ترجمة
Yes.
ವಿಘ್ನೇಶ್ವರ ವಿನಾಯಕ ವಿಘ್ನೇಶ್ವರ ವಿನಾಯಕ ವಿಘ್ನೇಶ್ವರ ವಿನಾಯಕ ವಿಘ್ನೇಶ್ವರ ವಿನಾಯಕ ವಿಶ್ವದ ಕನೈಯಾ
माँ भाप बैया Ramakrishna Shiva Shakti Prema Rupa Sai
कृष्ण शिव शक्ति प्रेम रूप साई राम कृष्ण शिव प्रेम रूप साई युग अवतार बाबा से सत्य साई बाबा से सत्य साई युगावतार बाबा से सत्य साई अंतरंग साई अनादनाद साई अंतरंग साई अनादनाद साई दीन बंधु साई करुण सिंधु साई बंधु साई करुण सिंधु साई अंतरंग साई अनादनाद साई अंतरंग साई अनादनाद साई राम कृष्ण शिव शक्ति प्रेम रूप साई राम कृष्ण शिव युग अवतार बाबा से सत्य साई युग अवतार बाबा से सत्य साई युग अवतार बाबा से सत्य साई साई माता जय जगदम्बी जय जगदम्बी माँ
ಕೀರ್ತ ಚೋರಾಯ ಶೋಧ ಕೆ ಬಾಲ್ ನವನೀತ ಚೋರ ಗೋಪಾಲ ಗೋಪಾಲ್ ಗೋವರ್ಧನ ಧರ ಗೋಪಾಲ್
ಭವ ಭಯಹರಣ ವಂದಿತ ಚರಣ ಭವ ಭಯಹರಣ ವಂದಿತ ಚರಣ ಭವ ಭಯಹರಣ ವಂದಿತ ಚರಣ ಭವ ಭಯಹರಣ ವಂದಿತ ಚರಣ ಜಯನಾದ ಜಯ ಮಾಧವ ನಾರಾಯಣ ನಾರಾಯಣ ಓಂ ಸತ್ಯ ನಾರಾಯಣ ನಾರಾಯಣ ಓಂ ಓಂ ಜಯ ಸ
समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु भगवान श्री सत्य साई बाबा जी की जय।